श्रीगुरुभ्यो नमः। श्रीदत्त अथर्वशीर्षम्। ॐ नमो भगवते दत्तात्रेयाय अवधूताय दिगंबराय विधिहरिहराय आदितत्त्वाय आदिशक्तये। त्वं चराचरात्मकः सर्वव्यापी सर्वसाक्षी त्वं धिक्कालातीतः त्वं द्वन्द्वातीतः त्वं विश्वात्मकः त्वं विश्वाधारः विश्वेशः विश्वनाथः त्वं विश्वनाटकसूत्रधारः त्वमेव केवलं कर्तासि त्वम् अकर्तासि च नित्यम्। त्वम् आनन्दमयः ध्यानगम्यः त्वम् आत्मानन्दः त्वं परमानन्दः त्वं सच्चिदानन्दः त्वमेव चैतन्यः चैतन्यदत्तात्रेयः। ॐ चैतन्यदत्तात्रेयाय नमः। त्वं भक्तवत्सलः भक्ततारकः भक्तरक्षकः दयाघनः भजनप्रियः त्वं पतितपावनः करुणाकरः भवभयहरः। त्वं भक्तकारणसम्भूतः अत्रिसुतः अनसूयात्मजः त्वं श्रीपादश्रीवल्लभः त्वं गाणगग्रामनिवासी श्रीमन्नृसिंहसरस्वती त्वं श्रीनृसिंहभानः अक्कलकोटनिवासी श्रीस्वामी समर्थः त्वं करवीरनिवासी परमसद्गुरु श्रीकृष्णसरस्वती त्वं श्रीसद्गुरुमाधवसरस्वती त्वं स्मर्तृगामी श्रीगुरुदत्तः शरणागतोऽस्मि त्वां दीने आर्ते मयि दयां कुरु। तव एकमात्रदृष्टिक्षेपः दुरितक्षयकारकः हे भगवन् वरद दत्तात्रेय मामुद्धर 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 इति प्रार्थयामि। ॐ द्रां दत्तात्रेयाय नमः। ॐ दिगंबराय विद्महे अवधूताय धीमहि तन्नो दत्तः प्रचोदयात्। इति श्रीदत्त अथर्वशीर्षं सम्पूर्णं शुभम्।